ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। हरिः ॐ। ईखे त्वा ऊर्जे त्वा वायवः स्थ देवाः वः सविता प्र अर्पयतु श्रेष्ठतमायेत् श्रेष्ठतमाय कर्मणे आप्यायध्वम् अग्न्याः इन्द्राय भागम् प्रजावतीरिति प्रजावतीः अनमीवाः अयक्ष्माः मा वः स्तेनः ईशत मा अगषड्गोस इत्यगषड्गोसः ध्रुवाः अस्मिन् गोपताविति गोपतौ स्यात् बद्भिः यजमानस्य पशून् पाहि वसोः पवित्रम् असि द्यौः पृथिवी मातरिश्वनः घर्मः विश्वधा इति विश्वधाः परमेण धाम्ना दृग्गुहस्व मा भाः मा ते यज्ञपतिरिति यज्ञपतिः वारेखीत शतधारमिति शतधारम् सहस्रधारमिति सहस्रधारम् देवः त्वा सविता पुनातु वसोः पवित्रेण शतधारेणेति शतधारेण सुप्वेति सुप्वा काम् अदुक्षः सा विश्वायुरिति विश्व आयुः विश्वकर्मेति विश्वकर्मा विश्वधाया इति विश्वधायाः इन्द्रस्य त्वा भागम् सोमेन आतनच्मि विष्णो इति विष्णो हव्यम् रक्ष अग्ने व्रतपद इति व्रतपते व्रतम् चरिष्यामि तत शकेयम् तत मे राध्यताम् इदम् अहम् अनृतात् सत्यम् उप एमि कः त्वा जुनक्ति सः कस्मै तस्मै कर्मणे वाम् वेखाय वाम् प्रत्युष्टमिति प्रतिउष्टम् रक्षः प्रत्युष्टा इति प्रतिउष्टाः अरातयः निष्टप्तम् निस्तप्तमिति निस्तप्तम् रक्षः निष्टप्ताः निस्तप्ता इति निस्तप्ताः अरातयः उरु अन्तरिक्षम् अनु एमि धूः असि धुर्व धुर्वन्तम् धुर्वतम् जः अस्मान्न धुर्वति तम् धुर्व जम् वयम् धुर्वामः देवानाम् असि वह्नितममिति वह्नितमम् सस्नितममिति सस्नितमम् पप्रितममिति पप्रितमम् दुष्टतममिति दुष्टतमम् देवहूतममिति देवहूतमम् अर्हुतम् असि हविर्धानमिति हविः धानम् विष्णुः त्वा क्रमतम् उरु वाताय अपहतमित्यपहतम् रक्षः यच्छन्तम् पञ्च देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्याम् पूष्णः हस्ताभ्याम् अग्नये जुष्टम् गृह्णामि अग्निहोमाभ्याम् जुष्टम् गृह्णामि भूताय त्वा न अरातये स्वाहा अभिविखेखमित्यभिविखेखम् दृग्गुहन्ताम् दुर्जाः पृथिव्याम् उरु अन्तरिक्षम् अनु एमि उर्वन्तरिक्ष पृथिव्याः त्वा नाभौ साधयामि अदित्याः उपस्थ इत्युपस्थे अग्ने हव्यम् रक्ष पवित्रे इति पवित्रे स्थः वैष्णव्यौ सवितुः वः प्रसव इति प्रसवे। उत पुनामि अच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिरिति रश्मिभिः देवीः आपः अग्रे गुव इत्यग्रे गुवः अग्रे पुव इत्यग्रे पुवः अग्रे इमम् अद्य यज्ञम् नयत अग्रे यज्ञपतिमिति यज्ञपतिम् सुधातुमिति सुधातुम् यज्ञपतिमिति यज्ञपतिम् देवयुवमिति देवजुवम् जुह्माः इन्द्रः अवृणीत वृत्रतूर्ज इति वृत्रतूर्जे जूयम् इन्द्रम् अवृणीध्वम् वृत्रतूर्ज इति वृत्रतूर्जे प्रोक्षिता इति प्रक्षिताः स्थ अग्नये त्वा दुष्टम् प्रोक्षामि अग्निहोमाभ्याम् दैव्याय कर्मणे शुन्धध्वम् देवयज्ञाय इति देवयज्ञायै जतवः अशुद्धाः पराजग्नुरिति पराजग्नुः इदम् वः तत शुन्धामि शर्म असि अवधूतमित्यवधूतम् रक्षः अवधूता इत्यवधूताः अरातयः अदित्याः त्वक असि प्रति त्वा अदितिः वेत्तु अद्रिः असि वानस्पत्यः ग्रावा असि पृथुबुध्न इति पृथुबुध्नः प्रति त्वा अदित्याः त्वक वेत्तु अग्नेः तनुः असि वाचः विसर्जनमिति विसर्जनम् देववीतय इति देववीतये त्वा गृह्णामि बृहद्ग्रावेति बृहत ग्रावा असि वानस्पत्यः सः इदम् देवेभ्यः हविः शमीक्व शमिक्वेति शमिक्व सुशमीति सुशमी शमीक्व शमिक्वेति शमिक्व हविः कृत हविः कृदिति हविः कृत आ इहि कुक्कुटः असि मधुजिह्व इति मधुजिह्वः इखम् ऊर्जम् आ वद त्वया वयम् संघातगु संघातमिति संघातम् संघातम् जेख्म वरेख वृद्धमिति वरेख वृद्धम् असि प्रति त्वा वरेख वृद्धमिति वरेख वृद्धम् वेत्तु परापूतमिति परापूतम् रक्षः परापूता इति परापूताः अरातयः अपहतमित्यपहतम् रक्षः वायुः वः विनक्तु देवः वः सविता हिरण्यपाणिरिति हिरण्यपाणिः प्रति गृह्णातु अच्छिद्रेण पाणिना दृष्टिः असि अप अग्ने अग्निम् आमादमित्याम अदम् जहि निः क्रव्यादमिति क्रव्यादम् सेध आ देवयजमिति देवयजम् वह ध्रुवम् असि पृथिवीम् दृग्गुह ब्रह्मवनीति ब्रह्मवनि त्वा क्षत्रवनीति क्षत्रवनि सजातवनीति सजातवनि उपदधामि भ्रातृव्यस्य वधाय अग्ने ब्रह्म गृह्णीक्व धरुणम् अन्तरिक्षम् धर्त्रम् दिवम् विश्वाभ्यः त्वा आशाभ्यः उपदधामि भ्राचितः स्थ ऊर्ध्वचित इत्यूर्ध्वचितः भृगूणाम् अङ्गिरसाम् तपसा तप्यध्वम् दिखना असि पर्वती प्रति त्वा अदित्याः त्वक वेत्तु दिवः स्कम्भनीः असि दिखना असि पार्वत्यै प्रति पर्वत्वा पर्वती वेत्तु धन्यम् असि धिनुहि देवान्न प्राणाय त्वा उदानायेत्युत आनाय व्यानायेति वि आनाय दीर्घम् अनु प्रसितिमिति प्रसितिम् आयुखे धम्म चक्षुषे त्वा महीनम् पयः असि। सम्म वपामि आपः ओषधीभिः ओषधयः रसेन रेवतीः जगतीभिः पृच्छन्तां मधुमतीति मधुमतीः मधुमतीभिरिति मधुमतीभिः पृच्छन्तां जनयित्यै त्वा सम्मा जौ मे इदं मा अग्नेः इदं मा अग्निहोमयोः इखे त्वा घर्मः असि विश्वायुरिति विश्व आयुः उरुप्रथा इत्युरुप्रथाः उरुप्रथस्व उरु ते यज्ञपतिरिति यज्ञपतिः प्रथताम् अग्निः ते त्वचं मा हिगोषीत देवः त्वा सविता श्रपयतु वरिष्ठे अधि नाके मा भेः मा सम्म विक्थाः अतमेरुः यज्ञः अतमेरुः यजमानस्य प्रजेति प्रजा भूयात् त्रिताय त्वा द्विताय एकताय आददे अध्वरकृतमित्यध्वरकृतम् देवेभ्यः इन्द्रस्य बाहुः असि दक्षिणः सहस्रवृष्टिरिति सहस्रवृष्टिः शततेजा इति शततेजाः वायुः असि तिग्मतेजा इति तिग्मतेजाः द्विखदः वदः पृथिवी देवयजनीति देवजनी ओषध्याः ते मूलं मा हिगोशिखं व्रजं गच्छ गोष्ठानं गोस्थानमिति गोस्थानं वरेहतु ते द्यौः बधान देव सवितरिति सवितः परमस्यां पृथिव्यां शतेन पाशैः जः अस्मान्न द्वेष्टिजं च वयं विह्मः तम् अतः मा मौक अप अररुं पृथिव्यै देवयजनादिति देवयजनात् पद्यासम् अररो इत्यररो दिवं मा कप्तः द्रप्सः ते द्यां मा स्कन्न गायत्रेण त्वा छन्दसा परिगृह्णामि त्रैष्टुभेन त्रैस्तुभेनेति त्रैस्तुभेन जागतेन सूक्ष्मा च असि शिवा च असि स्योना सुखदा सुसदेति सुसदा ऊर्जस्वती पयस्वती पुरा क्रूरस्य विश्रेप इति विश्रेपः विरक्षिन्निति विरक्षिन्न उदादायेत्युत आदाय पृथिवीं जीवदानुमिति जीवदानुं जाम्म ऐरयन्न चन्द्रमसि स्वधाभिः ताम्म इत्यू धीरासः अनुदिश्येत्यनुदिश्य जजन्ते प्रोक्षणीरिति प्रोक्षणीः आसादय दिखतः वधः असि अनिशित इत्यनिशितः असि सपत्नक्षिदिति सपत्नक्षित वाजिनम् वा वाजेध्याया इति वाज इध्यायै सम्म मार्ज्मे अनिशितेत्यनिशिता असि सपत्नक्षिदिति सपत्नक्षित वाजिनीं वा वाजेध्याया इति वाज इध्यायै सम्म मार्ज्मे अदित्यैरास्ना असि विष्णोः वेक्पः असि ऊर्जे त्वा अदब्धेन त्वा चक्षुषा अवपश्यामि अग्नेः जिह्वा असि सुहुरिति सुहुः देवेभ्यः धाम्ने धाम्न इति धाम्ने धाम्ने मे भव जजुखे यजुख इति यजुखे जजुखे सवितुः त्वा तेजः असि शुक्रम् अमृतम् धाम नाम प्रियम् देवानाम् अनादिष्टम् देवयजनमिति देवयजनम् असि हरिः ओम् कृष्णः असि।